हरिः ॐ। एतां विष्णुरविचकरामेतरे धान्यदधे पादां समूढमस्य वाक्पुंसुरे स्वाहा। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशां वृषभाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगभिर्ध्यानगम्यां वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले विलेपनार्थे दिव्यचन्दनम्।